जय श्री कुल देवता। हमारे जीवन की हर कठिनाई, हर पीड़ा और हर संकट के पीछे कभी-कभी हमारे ही अज्ञान और भूलें छिपी होती हैं। कुलदेवी जो पीढ़ियों से हमारी रक्षक है, उन्हीं के चरणों में आज हम क्षमा की प्रार्थना करते हैं। यह कुलदेवी क्षमा याचना स्तोत्र न केवल हमारी गलतियों को क्षमा करवाता है, बल्कि घर परिवार से दुख, संकट और दोषों को दूर कर सुख शांति का प्रकाश लाता है। आइए प्रारंभ करते हैं कुलदेवी क्षमा याचना स्तोत्र के ये 11 पाठ। श्री कुलदेवी क्षमा याचना स्तोत्रम्। नमः कुलस्य मातॄणां, नमो देव्या विनायकं, प्रसीद मम मातस्त्वं क्षमस्व परदं शुभे। ज्ञाता ज्ञातकृतं दोषं मनसा कर्मणा गिरा, क्षमस्व भगवत्यम्ब श्रितं त्वद्रक्षणं मम। पूजां व्रतं जपो होमः यदि नित्यं न कृत्य मे, तथापि कुरु मे रक्षां करुणानिधि मातरे। त्वमेव कुलरक्षायै प्रकटे नित्यदा स्थिते, दोषान् शेषान् निर्हृत्य गृहं शान्तिपरं कुरु। अनाथस्य च शून्यस्य त्वं माता परमेश्वरी, गृहक्लेशं समाप्यैव सौख्यं दास्यसि नः सदा। यदुक्तं कटुवाक्यं मे गर्वदर्पसमन्वितं, तदपि त्वं क्षमस्वाशो शरण्ये करुणामयि। भक्तवत्सलमातस्त्वं सर्वजीवदयापरा, प्रसादं कुरु मे नित्यं निवार्याशु विपत्तयः। अज्ञानतस्तु यद्यद्वा पापं जातं ममानघे, तदक्षं कुरु मे मातः कुलदेवि नमोऽस्तु ते। त्वद्भक्तः सर्वदा रक्षः कुलदोषविनाशिनी, क्षमायाचे पुनः पुण्यं गृहं शान्तिपरं कुरु। नमः कुलस्य मातॄणां, नमो देव्या विनायकं, प्रसीद मम मातस्त्वं क्षमस्व परदं शुभे। ज्ञाता ज्ञातकृतं दोषं मनसा कर्मणा गिरा, क्षमस्व भगवत्यम्ब श्रितं त्वद्रक्षणं मम। पूजां व्रतं जपो होमः यदि नित्यं न कृत्य मे, तथापि कुरु मे रक्षां करुणानिधि मातरे। त्वमेव कुलरक्षायै प्रकटे नित्यदा स्थिते, दोषान् शेषान् निर्हृत्य गृहं शान्तिपरं कुरु। अनाथस्य च शून्यस्य त्वं माता परमेश्वरी, गृहक्लेशं समाप्यैव सौख्यं दास्यसि नः सदा। यदुक्तं कटुवाक्यं मे गर्वदर्पसमन्वितं, तदपि त्वं क्षमस्वाशो शरण्ये करुणामयि। भक्तवत्सलमातस्त्वं सर्वजीवदयापरा, प्रसादं कुरु मे नित्यं निवार्याशु विपत्तयः। अज्ञानतस्तु यद्यद्वा पापं जातं ममानघे, तदक्षं कुरु मे मातः कुलदेवि नमोऽस्तु ते। त्वद्भक्तः सर्वदा रक्षः कुलदोषविनाशिनी, क्षमायाचे पुनः पुण्यं गृहं शान्तिपरं कुरु। नमः कुलस्य मातॄणां, नमो देव्या विनायकं, प्रसीद मम मातस्त्वं क्षमस्व परदं शुभे। ज्ञाता ज्ञातकृतं दोषं मनसा कर्मणा गिरा, क्षमस्व भगवत्यम्ब श्रितं त्वद्रक्षणं मम। पूजां व्रतं जपो होमः यदि नित्यं न कृत्य मे तथापि कुरु मे रक्षां करुणानिधि मातरे। त्वमेव कुलरक्षायै प्रकटे नित्यदा स्थिते दोषान् शेषान् निर्हृत्य गृहं शान्तिपरं कुरु। अनाथस्य च शून्यस्य त्वं माता परमेश्वरी गृहक्लेशं समाप्यैव सौख्यं दास्यसि नः सदा। यदुक्तं कटुवाक्यं मे गर्वदर्पसमन्वितं तदपि त्वं क्षमस्वाशो शरण्ये करुणामयि। भक्तवत्सलमातस्त्वं सर्वजीवदयापरा प्रसादं कुरु मे नित्यं निवार्याशु विपत्तयः। अज्ञानतस्तु यद्यद्वा पापं जातं ममानघे तदक्षं कुरु मे मातः कुलदेवि नमोऽस्तु ते। त्वद्भक्तः सर्वदा रक्षः कुलदोषविनाशिनी क्षमायाचे पुनः पुण्यं गृहं शान्तिपरं कुरु। नमः कुलस्य मातॄणां नमो देव्या विनायकं प्रसीद मम मातस्त्वं क्षमस्व परदं शुभे। ज्ञाता ज्ञातकृतं दोषं मनसा कर्मणा गिरा क्षमस्व भगवत्यम्ब श्रितं त्वद्रक्षणं मम। पूजां व्रतं जपो होमः यदि नित्यं न कृत्य मे तथापि कुरु मे रक्षां करुणानिधि मातरे। त्वमेव कुलरक्षायै प्रकटे नित्यदा स्थिते दोषान् शेषान् निर्हृत्य गृहं शान्तिपरं कुरु। अनाथस्य च शून्यस्य त्वं माता परमेश्वरी गृहक्लेशं समाप्यैव सौख्यं दास्यसि नः सदा। यदुक्तं कटुवाक्यं मे गर्वदर्पसमन्वितं तदपि त्वं क्षमस्वाशो शरण्ये करुणामयि। भक्तवत्सलमातस्त्वं सर्वजीवदयापरा प्रसादं कुरु मे नित्यं निवार्याशु विपत्तयः। अज्ञानतस्तु यद्यद्वा पापं जातं ममानघे तदक्षं कुरु मे मातः कुलदेवि नमोऽस्तु ते। त्वद्भक्तः सर्वदा रक्षः कुलदोषविनाशिनी क्षमायाचे पुनः पुण्यं गृहं शान्तिपरं कुरु। नमः कुलस्य मातॄणां नमो देव्या विनायकं प्रसीद मम मातस्त्वं क्षमस्व परदं शुभे। ज्ञाता ज्ञातकृतं दोषं मनसा कर्मणा गिरा क्षमस्व भगवत्यम्ब श्रितं त्वद्रक्षणं मम। पूजां व्रतं जपो होमः यदि नित्यं न कृत्य मे तथापि कुरु मे रक्षां करुणानिधि मातरे। त्वमेव कुलरक्षायै प्रकटे नित्यदा स्थिते दोषान् शेषान् निर्हृत्य गृहं शान्तिपरं कुरु। अनाथस्य च शून्यस्य त्वं माता परमेश्वरी गृहक्लेशं समाप्यैव सौख्यं दास्यसि नः सदा। यदुक्तं कटुवाक्यं मे गर्वदर्पसमन्वितं तदपि त्वं क्षमस्वाशो शरण्ये करुणामयि। भक्तवत्सलमातस्त्वं सर्वजीवदयापरा प्रसादं कुरु मे नित्यं निवार्याशु विपत्तयः। अज्ञानतस्तु यद्यद्वा पापं जातं ममानघे तदक्षं कुरु मे मातः कुलदेवि नमोऽस्तु ते। त्वद्भक्तः सर्वदा रक्षः। कुलदोषविनाशिनी। क्षमायाचे पुनः पुण्यं गृहं शान्तिपरं कुरु। नमः कुलस्य मातॄणां नमो देव्या विनायकं। प्रसीद मम मातस्त्वं क्षमस्व परदं शुभे। ज्ञाता ज्ञातकृतं दोषं मनसा कर्मणा गिरा। क्षमस्व भगवत्यम्ब श्रितं त्वद्रक्षणं मम। पूजां व्रतं जपो होमः यदि नित्यं न कृत्य मे, तथापि कुरु मे रक्षां करुणानिधि मातरे। त्वमेव कुलरक्षायै प्रकटे नित्यदा स्थिते। दोषान् शेषान् निर्हृत्य गृहं शान्तिपरं कुरु। अनाथस्य च शून्यस्य त्वं माता परमेश्वरी। गृहक्लेशं समाप्यैव सौख्यं दास्यसि नः सदा। यदुक्तं कटुवाक्यं मे गर्वदर्पसमन्वितं, तदपि त्वं क्षमस्वाशो शरण्ये करुणामयि। भक्तवत्सलमातस्त्वं सर्वजीवदयापरा। प्रसादं कुरु मे नित्यं निवार्याशु विपत्तयः। अज्ञानतस्तु यद्यद्वा पापं जातं ममानघे, तदक्षं कुरु मे मातः कुलदेवि नमोऽस्तु ते। त्वद्भक्तः सर्वदा रक्षः कुलदोषविनाशिनी। क्षमायाचे पुनः पुण्यं गृहं शान्तिपरं कुरु। नमः कुलस्य मातॄणां नमो देव्या विनायकं। प्रसीद मम मातस्त्वं क्षमस्व परदं शुभे। ज्ञाता ज्ञातकृतं दोषं मनसा कर्मणा गिरा। क्षमस्व भगवत्यम्ब श्रितं त्वद्रक्षणं मम। पूजां व्रतं जपो होमः यदि नित्यं न कृत्य मे, तथापि कुरु मे रक्षां करुणानिधि मातरे। त्वमेव कुलरक्षायै प्रकटे नित्यदा स्थिते। दोषान् शेषान् निर्हृत्य गृहं शान्तिपरं कुरु। अनाथस्य च शून्यस्य त्वं माता परमेश्वरी। गृहक्लेशं समाप्यैव सौख्यं दास्यसि नः सदा। यदुक्तं कटुवाक्यं मे गर्वदर्पसमन्वितं, तदपि त्वं क्षमस्वाशो शरण्ये करुणामयि। भक्तवत्सलमातस्त्वं सर्वजीवदयापरा। प्रसादं कुरु मे नित्यं निवार्याशु विपत्तयः। अज्ञानतस्तु यद्यद्वा पापं जातं ममानघे, तदक्षं कुरु मे मातः कुलदेवि नमोऽस्तु ते। त्वद्भक्तः सर्वदा रक्षः कुलदोषविनाशिनी। क्षमायाचे पुनः पुण्यं गृहं शान्तिपरं कुरु। नमः कुलस्य मातॄणां नमो देव्या विनायकं। प्रसीद मम मातस्त्वं क्षमस्व परदं शुभे। ज्ञाता ज्ञातकृतं दोषं मनसा कर्मणा गिरा। क्षमस्व भगवत्यम्ब श्रितं त्वद्रक्षणं मम। पूजां व्रतं जपो होमः यदि नित्यं न कृत्य मे, तथापि कुरु मे रक्षां करुणानिधि मातरे। त्वमेव कुलरक्षायै प्रकटे नित्यदा स्थिते। दोषान् शेषान् निर्हृत्य गृहं शान्तिपरं कुरु। अनाथस्य च शून्यस्य त्वं माता परमेश्वरी। गृहक्लेशं समाप्यैव सौख्यं दास्यसि नः सदा। यदुक्तं कटुवाक्यं मे गर्वदर्पसमन्वितं, तदपि त्वं क्षमस्वाशो शरण्ये करुणामयि। भक्तवत्सलमातस्त्वं सर्वजीवदयापरा। प्रसादं कुरु मे नित्यं निवार्याशु विपत्तयः। अज्ञानतस्तु यद्यद्वा पापं जातं ममानघे तदक्षं कुरु मे मातः कुलदेवि नमोऽस्तु ते। त्वद्भक्तः सर्वदा रक्षः कुलदोषविनाशिनी। क्षमायाचे पुनः पुण्यं गृहं शान्तिपरं कुरु। नमः कुलस्य मातॄणां नमो देव्या विनायकं। प्रसीद मम मातस्त्वं क्षमस्व परदं शुभे। ज्ञाता ज्ञातकृतं दोषं मनसा कर्मणा गिरा। क्षमस्व भगवत्यम्ब श्रितं त्वद्रक्षणं मम। पूजां व्रतं जपो होमः यदि नित्यं न कृत्य मे तथापि कुरु मे रक्षां करुणानिधि मातरे। त्वमेव कुलरक्षायै प्रकटे नित्यदा स्थिते। दोषान् शेषान् निर्हृत्य गृहं शान्तिपरं कुरु। अनाथस्य च शून्यस्य त्वं माता परमेश्वरी। गृहक्लेशं समाप्यैव सौख्यं दास्यसि नः सदा। यदुक्तं कटुवाक्यं मे गर्वदर्पसमन्वितं तदपि त्वं क्षमस्वाशो शरण्ये करुणामयि। भक्तवत्सलमातस्त्वं सर्वजीवदयापरा। प्रसादं कुरु मे नित्यं निवार्याशु विपत्तयः। अज्ञानतस्तु यद्यद्वा पापं जातं ममानघे तदक्षं कुरु मे मातः कुलदेवि नमोऽस्तु ते। त्वद्भक्तः सर्वदा रक्षः कुलदोषविनाशिनी। क्षमायाचे पुनः पुण्यं गृहं शान्तिपरं कुरु। नमः कुलस्य मातॄणां नमो देव्या विनायकं। प्रसीद मम मातस्त्वं क्षमस्व परदं शुभे। ज्ञाता ज्ञातकृतं दोषं मनसा कर्मणा गिरा। क्षमस्व भगवत्यम्ब श्रितं त्वद्रक्षणं मम। पूजां व्रतं जपो होमः यदि नित्यं न कृत्य मे तथापि कुरु मे रक्षां करुणानिधि मातरे। त्वमेव कुलरक्षायै प्रकटे नित्यदा स्थिते। दोषान् शेषान् निर्हृत्य गृहं शान्तिपरं कुरु। अनाथस्य च शून्यस्य त्वं माता परमेश्वरी। गृहक्लेशं समाप्यैव सौख्यं दास्यसि नः सदा। यदुक्तं कटुवाक्यं मे गर्वदर्पसमन्वितं तदपि त्वं क्षमस्वाशो शरण्ये करुणामयि। भक्तवत्सलमातस्त्वं सर्वजीवदयापरा। प्रसादं कुरु मे नित्यं निवार्याशु विपत्तयः। अज्ञानतस्तु यद्यद्वा पापं जातं ममानघे तदक्षं कुरु मे मातः कुलदेवि नमोऽस्तु ते। त्वद्भक्तः सर्वदा रक्षः कुलदोषविनाशिनी। क्षमायाचे पुनः पुण्यं गृहं शान्तिपरं कुरु। नमः कुलस्य मातॄणां नमो देव्या विनायकं। प्रसीद मम मातस्त्वं क्षमस्व परदं शुभे। ज्ञाता ज्ञातकृतं दोषं मनसा कर्मणा गिरा। क्षमस्व भगवत्यम्ब श्रितं त्वद्रक्षणं मम। पूजां व्रतं जपो होमः यदि नित्यं न कृत्य मे तथापि कुरु मे रक्षां। करुणानिधि मातरे। त्वमेव कुलरक्षायै प्रकटे नित्यदा स्थिते। दोषान् शेषान् निर्हृत्य गृहं शान्तिपरं कुरु। अनाथस्य च शून्यस्य त्वं माता परमेश्वरी। गृहक्लेशं समाप्यैव सौख्यं दास्यसि नः सदा। यदुक्तं कटुवाक्यं मे गर्वदर्पसमन्वितं तदपि त्वं क्षमस्वाशो शरण्ये करुणामयि। भक्तवत्सलमातस्त्वं सर्वजीवदयापरा। प्रसादं कुरु मे नित्यं निवार्याशु विपत्तयः। अज्ञानतस्तु यद्यद्वा पापं जातं ममानघे तदक्षं कुरु मे मातः कुलदेवि नमोऽस्तु ते। त्वद्भक्तः सर्वदा रक्षः कुलदोषविनाशिनी। क्षमायाचे पुनः पुण्यं गृहं शान्तिपरं कुरु। श्रीकुलदेवी क्षमायाचना स्तोत्रं श्रीकुलदेव्यार्पणमस्तु।